आपोहिष्ठामिजो भुवस्तान ऊर्जेर्धातन महेरणादिचक्षुषे योमशिवतमोरसस्तुस्य भानिददेहनः उषतीरिमवादरः तस्मा अरङ्गवामवोरस्य क्षया रजिन्वथ आपो जनगथा जनः दिविश्रयस्वान्तरिक्षेतुदस्य पृथिव्या ब्रह्मवर्चसमसि ब्रह्मवर्चसायत्वा वाङ्ग्रहान् गृह्णाति आप्याजस्व समेतुते विश्वजस्वमवृष्टिरम् आप्याजस्वमजन्तमसोम विश्वाभिरोतिभिः भवानस्य प्रथस्तमः सन्ते पजागुंसि समजन्तवाजाः संवृष्टिराण्यभिमातिशाः आप्याजमानो अमृताय सोमदिविश्रवागस्युत्तमानधिश्वा सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्वमा भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां